भगवते वासुदेवाय। सप्तमः स्कन्धः। अथ प्रथमोऽध्यायः। राजोवाच समः प्रियः सुहृद्ब्रह्मन् भूतानां भगवान् स्वयं। इन्द्रस्यार्थे कथं दैत्या न वधेद्विषमो यथा। न ह्यस्यार्थः सुरगणैः साक्षान्निःश्रेयसात्मनः। नैवासुरेभ्यो विद्वेषो नोद्वेगश्चागुणस्य हि। इति नः सुमहाभाग नारायणगुणान् प्रति संशयः सुमहान् जातस्तद्भवांश्छेत्तुमर्हति। श्रीशुक उवाच साधु पृष्टं महाराज हरेश्चरितमद्भुतं। यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनम्। गीयते परमं पुण्यमृषिभिर्नारदादिभिः। नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथाम्। निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृतेः परः। स्वमाया गुणमाविश्य बाध्यबाधकतां गतः। सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः। न तेषां युगपद्राजन् ह्रास उल्लास एव वा। जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान्। तमसो यक्षरक्षांसि तत्कालानुगुणो भजत्। ज्योतिरादिरिवा भाति सङ्घातान्न विविच्यते। विदन्त्यात्मानमात्मस्थं मथित्वा कवयोऽन्ततः। यदा शिश्रेक्षुः पुरयात्मनः परो रजः सृजत्येष पृथक् स्वमायया। सत्त्वं विचित्रासुरिरंसुरेश्वरः स ईष्यमाणस्तमयैरजत्यसौ। कालं चरन्तं सृजति स आश्रयं प्रधानपुंभ्यां नरदेव सत्यकृत्। य एष राजन्नपि कालयेषिता सत्त्वं सुरानीकमिवैधयत्यतः। तत्प्रत्यनीका न सुरान् सुरप्रियो रजस्तमस्कान् प्रमिणोत्युरुस्रवाः। अत्रैवोदाहृतः पूर्वमितिहासः सुरर्षिणा। प्रीत्या महाक्रतौ राजन् पृच्छते जातशत्रवे। दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतौ। वासुदेवे भगवति सायुज्यं चेदिभूभुजः। तत्रासीनं सुरऋषिं राजा पाण्डुसुतः क्रतौ। पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदं। युधिष्ठिर उवाच अहो अत्यद्भुतं ह्येतद् दुर्लभैकान्तिनामपि। वासुदेवे परे तत्त्वे प्राप्तिश्चैद्यस्य विद्विषः। एतद्वेदितुमिच्छामः सर्व एव वयं मुने। भगवन्निन्दया वेनो द्विजैस्तमसि पातितः। दमघोषसुतः पाप आरभ्य कलभाषणात्।
सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रश्च दुर्मतिः सपतो रसकृद्विष्णुं यद्ब्रह्म परमव्ययम् स्वित्रो न जातो जिह्वायां नान्धं विविशतुस्तमः कथं तस्मिन् भगवति दुरवग्राहधामनि पश्यतां सर्वलोकानां लयमीयतुरञ्जसा एतद्भ्राम्यति मे बुद्धिर्दीपार्चिरिव वायुना ब्रूह्ये तदद्भुततमं भगवांस्तत्र कारणम् श्रीशुक उवाच राज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः तुष्टः प्राह तमाभाष्य शृण्वत्यास्तत्सदः कथाः नारद उवाच निन्दनस्तव सत्कार न्यक्कारार्थं कलेवरं प्रधानपरयो राजन् न विवेकेन कल्पितं हिंसा तदभिमानेन दण्डपारुष्ययोर्यथा वैषम्यमिह भूतानां ममाहमिति पार्थिव यन्निबद्धोऽभिमानोऽयं तद्वधात् प्राणिनां वधः तथा न यस्य कैवल्यादभिमानोऽखिलात्मनः परस्य दमकर्तुर्हि हिंसा केनास्य कल्प्यते तस्माद्वैरानुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्ज्यात् कथञ्चिन्नेक्षते पृथक् यथा वैरानुबन्धेन मर्त्यस्तन्मयतामियात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः पेशस्कृतारुद्धः कुड्यायां तमनुस्मरन् संरम्भभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवति मायामनुज ईश्वरे वैरेण पूतपाप्मानस्तमापुरनुचिन्तया कामाद्वेषाद् भयात् स्नेहाद् यथा भक्तेश्वरे मनः आवेश्य तदघं हित्वा बहवस्तद्गतिं गताः गोप्यः कामाद् भयात् कंसो द्वेषाच्चैद्यादयो नृपाः सम्बन्धाद् विष्णयः स्नेहाद् यूयं भक्त्या वयं विभो कथमोऽपि नवेनः स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् मातृस्वसेयो वश्चैद्यो दन्तवक्त्रश्च पाण्डव पार्षदप्रवरौ विष्णोर्विप्रशापात्पदाच्युतौ युधिष्ठिर उवाच कीदृशः कस्य वा शापो हरिदासाभिमर्शनः अश्रद्धेय इवा भाति हरेरेकान्तिनां भवः देहेन्द्रियासु हीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्ध मेतदाख्यातुमर्हसि नारद उवाच एकदा ब्रह्मणः पुत्रा विष्णोर्लोकं यदृच्छया सनन्दनादयो जग्मुश्चरन्तो भुवनत्रयं पञ्चषड्ढायनार्भाभाः पूर्वेषामपि पूर्वजाः दिग्वाससः शिशून्मत्वा
द्वाहस्थौ तान् प्रत्यसेधताम् असपन् कुपिता एवं युवां वासं न चार्हतः रजस्तमोभ्यां रहिते पादमूले मधुद्विषः पापिष्ठामासुरीं योनिं बालिशौ यातमास्वतः एवं सप्तौ स्वभवनात् पतन्तौ तैः कृपालुभिः प्रोक्तौ पुनर्जन्मभिर्वां त्रिभिर्लोकाय कल्पताम् जज्ञाते तौ दितेः पुत्रौ दैत्यदानववन्दितौ हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षोऽनुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षोऽधरोद्धारे बिभ्रतासौ करं वपुः हिरण्यकशिपुः पुत्रं प्रहरादं केशवप्रियं जिघांसुरकरोन्नाना यातना मृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनं भगवत्तेजसा स्पृष्टं नाशक्नोद्धन्तुमुद्यमैः ततस्तौ राक्षसौ जातौ केशिन्यां विस्रवः सुतौ रावणः कुम्भकर्णश्च सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा न्यहनच्छापमुक्तये रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियौ जातौ मातृस्वसरात्मजौ तव अधुना शापनिर्मुक्तौ कृष्णचक्रहताङ्घसौ वैरानुबन्धतीव्रेण ध्यानेनाच्युतसात्मतां नीतौ पुनर्हरेः पार्श्वं जगमतुर्विष्णुपार्षदौ युधिष्ठिर उवाच विद्वेषो दयिते पुत्रे कथमासीन्महात्मनि ब्रूहि मे भगवन्येन प्रहरादस्याच्युतात्मता। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रहरादचरितोपक्रमे प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु।